खड्गं चक्रगदेषु चापपरिघान् शूलम्बुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्त्वस्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्रक्परशृङ्गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्तैः प्रसन्नाननां शेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् अस्ताब्जैर्दधतीं घनान्तविलसत् सीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महा ऊर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्।